വചം അസ ചിഗസ് ബ്രഹ്മ ഋഷി അനുഷ്ടു ഛന്ദ ചാമുണ്ടാദന്യാസോക്തമാതരൂബീജം ദിഗന്ധദീജദംബാ പ്രീത്യ സപ്തശതീ പാഠാംഗജപേ വിനിയോഹ്ചണ്ഡിഗായ मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वक्षागरं नृणां यन्न कस्यचिदाख्यादं तन्मे ब्रूहिपितामह ब्रह्मोवाच अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीदि द्वितीयं ब्रह्मचारिणि तृतीयं चन्द्रखण्डेदि कूष्माण्डेति चतुर्थकम् पञ्चमं स्कन्दमादेदि षष्टं कात्यायनीदि च सप्तमं कालरात्रीदी, महागौरीदि च नवमं सिद्धिदा प्रोक्ता नवदुर्गा प्रकीर्तिदा त्यानेतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गोरणे विषमे दुर्गमे चैव भयार्ता शरणं गदा न तेषां जायते किञ्चित् अशुभं ऋणसङ्गडे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृदा नूनं तेषा मृद्धिप्रजायते प्रेदसंस्तादु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी कौमारी कौमारीशिखिवाहना ब्राह्मीहंसमारूढा सर्वाभरणभूषिता नानाभरणशोभाठ्या नानारोपशोभिता दृश्यन्ते रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेडगं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शार्ङ्गायुधमनुत्तमम् दैत्यानां देहनाशाय भक्तानांभयाय च धारयन्त्यायुधा निं देवानां च हिदाय वै महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवि दुष्ट क्षी भयवर्धिनी प्राच्यां रक्षतु मामैन्द्री आत्नेयामग्निदेवता दक्षिणेव दुवाराहि नैरृत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेत् वायव्यां मृगवाहिनी उदीच्यां पादुकौबेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् अधस्ताद् तथा एवं दशदिशो चामुण्डा चामुण्डाशववाहना जयामे चाग्रदपादु विजया पादु पृष्ठद अजिदा वामपार्श्वे दु दक्षिणे चा शिखामुद्योदिनी रक्षेत् उमामूर्ध्नि व्यवस्थिता मालाधरी ललाडे ला च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्राजभ्रुवोर्मध्ये यमखण्डा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौकालिका कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरी चामृतकला जिह्वायां तु सरस्वती दन्दान् रक्षतु कौमारी कण्ठमथ्ये तु चण्डिका खण्डिकां चित्रखण्डा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवं शेधनुर्धरी नीलग्रीवाबहिकण्ठे नलिकां नलकूबरी खड्गधारिण्युभौ स्कन्धौ बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखाशूलेश्वरी रक्षेत् कुक्षौ वृक्षेन्नलेश्वरी स्तनौ महादेवी मनशोगविनाशिनी हृदयं लिलितादेवी ह्युदरं शूलधारिणी नाभिं च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतनाथा च मे गुदं महिषवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जम्खे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंही च पादपृष्ठेमितौजसि पादाङ्गुली श्रीधरी च पादाधस्थलवासिनी नखान्दंष्ट्राकराळी च रोमकूपाणि कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसा मेदांसि पार्वती आन्द्राणि कालिरात्रिश्च पित्तकुडेश्वरी पद्मावती पद्मकोशी कफेचूडामणिस्तथा ज्वालामुखीनः ज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रिक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणि प्राणापानौ तथा व्यानसमानोदानमेव च यशकीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्षचण्डि पुत्रान् रक्षेन्महालक्ष्मी भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षे विजया सर्वदस्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ती पावनाशिनी पदमेकं न गच्छेत्तु यदिच्छेत् शुभमात्मन कवचेनावृदो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिका यं यं चिन्तयदे कामं तं तमाप्नोति निश्चितम् परमैश्वर्यमतुलं प्राप्स्यदे भूतले पुमान् निर्भयो जायदे मर्त्य सङ्ग्रामेश्वपराजिता त्रैलोक्ये तु भवेत् पूज्य कवचेनावृद इदं तु देव्या कवचं देवानामपि दुर्लभम् यः पठेत् प्रयदो नित्यम् त्रिसन्ध्यं श्रद्धयान्विता दैवीकला भवेत्तस्य त्रैलोक्ये चापराजित जीवेद्वर्षशतं साग्रम् अपमृत्युविवर्जित नश्यन्ति व्याधय सर्वे लूता विस्फोटकादय स्थावरं जङ्गमं चाबि कृत्रिमं अद्विशं, आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा, खेचराश्चैव जलजाश्च सहजाकुलजामाला दागिनीशाकिनी तथा अन्तरिक्षचराखोरा दागिन्यश्च महाबला गृहभूदपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेदालाः भैरवादय नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञ तेजोवृद्धिकरं परम् यशसा वर्धते सूपि कीर्तिमण्डितभूतले जपेत्सप्तशदीं चण्डीं कृत्वा दुकवचं पुरा यावद्भूमण्डलं तिष्ठेत् स तावत्तिष्ठति मेदिन्यां सन्दति पुत्रपौत्रिः देहान्ते परमं स्थानं यत्सुरैरविदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया ശ്രീവരാഹപുരാണേ ഹരിഹരവിരചിതം ദിവ്യ കവചം